अपराधक्षमापनस्तोत्रम् रसज्ञावशातारकं स्वादुलभ्यम् गृहीतं कदाचिन्नतेनामदत्त क्षमस्वापराधं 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 प्रभो क्लिन्न चित्त वियोऽन्यन्तरे दैवदार्ढ्याद्विभो प्राग् गृहीतं कदाचिन्नतेनामदत्त क्षमस्वापराधं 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 प्रभो क्लिन्न चित्त मया मातृगर्भस्थितिप्राप्तकष्टाद् गृहीतं कदाचिन्नतेनामदत्त क्षमस्वापराधं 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 प्रभो क्लिन्न चित्त मया जातमात्रेण सम्मोहितेन गृहीतं कदाचिन्नतेनामदत्त क्षमस्वापराधं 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 प्रभो क्लिन्नचित्त मया क्रीडनासक्तचित्तेन बाल्ये गृहीतं कदाचिन्नतेनामदत्त क्षमस्वापराधं क्षमस्वापराधम् क्षमस्वापराधं प्रभो क्लिन्न चित्त मया यौवने ज्ञानतो भोगतोषाद् गृहीतं कदाचिन्नतेनामदत्त क्षमस्वापराधं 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 प्रभो क्लिन्न चित्त मया स्थाविरे निघ्न सर्वेन्द्रियेण गृहीतं कदाचिन्नते नाम दत्त क्षमस्वापराधं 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 प्रभो क्लिन्न चित्त ऋषी केशमेवाङ्मनःकायजातम् हरे ज्ञानतो ज्ञानतो विश्वसाक्षिन् क्षमस्वापराधं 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 प्रभो क्लिं चित्त स्मृतो ध्यात आवाहितोऽस्यर्चितो वा न गीतस्तुतो वन्दितो वा न जप्तः क्षमस्वापराधं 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 प्रभो क्लिन्न चित्त दयाब्धिर्भवादृग्नसागाश्च मादृग् भवत्यात्मन्तोर्भवाम्ने शरण्यः यथालम्बनं भूर्हि भूनिःसृताङ्घ्रे रीतिप्रार्थितं दत्तशिष्येण सारम् क्षमस्वापराधम् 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 प्रभो क्लिन्न चित्त इति श्रीपरमहंसपरिव्राजकाचार्य श्रीवासुदेवानन्दसरस्वतीस्वामिमहाराजकृत अपराधक्षमापनस्तोत्रम् सम्पूर्णम्